ऋणाय नमः शंगाय नमः शपथये नमः उग्राय च भीमाय नमः अग्रे वधाय च दूरे वधाय नमः हन्त्रे च हनीयसे नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शंभवे नमः जोभवे नमः शंकराय नमः स्कराय नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय नमः पार्याय च भार्याय नमः प्रतरणाय चौत्रणाय नमः आधार्याय च लाद्याय नमः षष्प्याय च फेन्याय नमः गत्याय च प्रभाक्याय च नमः हिरण्याय प्रवत्याय नमः किंसलाय दक्षिणाय नमः कवर्तने च बलस्ते नमः गोष्ठ्याय च कृत्याय नमः तल्प्याय च घेक्याय नमः काट्याय च कक्वरेष्टाय नमः हृदयाय नमः हेष्प्याय नमः पाकुं सप्याय च रजस्त्याय नमः षष्क्याय च हृत्याय नमः लोप्याय च लोप्याय च नमः पूर्व्याय च सौर्म्याय नमः पर्ण्याय च वर्णसद्याय नमः विक्रमाणाय च विघ्नदे च नमः आख्यदे च प्रख्यदे च नमः वक्किरकेभ्यो देवानागमहृदयेभ्यो नमः विक्षीणकेभ्यो नमः वचन्मत्केभ्यो नमः अनिरहतेभ्यो नमः आमीवत्केभ्यः द्रापे अंधतत्पदे दरिद्रनिर्लोहितां येषां पुरुषाणां येषां पशूनां माभैर्मा रोमो येषां किञ्चनाममतो याते रुद्रस्य वातनो शिवा विस्वाहा भेषजी शिवा रुद्रस्य भेषजी तया नो मृतजीवसे इमाकुं रुद्राय तपसे वर्धने क्षेद्वीराज प्रभरामहे मतो यथा न सपदत्पदे चतुष्पदे विश्वं विष्टङ्ग्रामे अस्मिन्ननातुरो मृणानोर्द्रोतनोमेस्कृत क्षेद्वीराजा नमसा विधेमते यच्छन्तु योश्च मुनिराज देवदातस्यामतवर्धप्रणीतौ मानो महान्तमानोर्भगं मानवक्षन्तमानवक्षतौ मानवधेः पितरमोद मातरं प्रियामानस्तर्वोर्ध्वनीर्षः मानस्तोकेतनजयमानः आयुष्मानो घोषमानो अश्वेश्वरीर्षः वीरान्मानोर्द्रभामितोपदीर्विष्पन्दो नमसा विधेमते आराध्य गोज्ञोदपूर्णज्ञे क्षेद्वीराजा सुमनमस्मेते अस्तु रक्षा च नवदेव बृहद्विदा जनधर्म यच्छद्विपरः सुहेशृङ्गर्थनिवारं मृगन्न भीमो महत्त्वमुग्रौ मृडाचरित्रैर्ध्रस्तवानो न्यन्तस्पन्नबन्धुसेनाः पर्णारुद्रस्य हेद्रमग्निवर्त्वेषति दुर्मद्रघायोः अवस्थरामगवद्भक्तनुष्णमीड्वस्तोकायतनयाजनुडयां मीढुत्तमधुपदमधुवनुत्मना भव परमे वृक्षाय धन्वदाजगुप्तं मसानाच रविनागम्यभ्रदागेः विकिरदविलोहितनमस्तस्तु भगवः याते सहस्रगं हेतयोन्यमस्पन्नबन्धुताः सहस्राणुसहस्रदावाहवोस्तव हेतयः तासामीदानो भगवत्पराची नामखाकृतिं सहस्राणुसहस्रसो ये रुद्रादिभूम्यां तेषां सहस्रयोजने वधन्वानतन्मसीम् अस्मिन्माहात्यार्नवे